वराहस्वरूपां सुपीताम्बराढ्यां महाघोरदंष्ट्रां सुनीलप्रभां च जयां क्रोधरूपां विशुक्रादिहन्त्रीं भजे दण्डिनीं कीर्तिदां धर्मरूपाम् सुशङ्खं सुचक्रं सुपाशाङ्कुशं च सुदण्डं हलं भीतिनाशं वरं च करैर्धारयन्तीं सदानन्ददात्रीं भजे दण्डिनीं क्रोढवक्त्रां प्रसन्नां चिदानन्दपूर्णां महाप्राणरूपां हरिद्राप्रियां भूमितत्त्वां सुशान्तां त्रिलोकेश्वरीं पौत्रिणीं युद्धरूपां भजे दण्डिनीं भूमिपालां श्रियं च कृपासागरां भक्तपूज्यां मदम्बां सदा सत्स्वरूपां धरापालिनीं च धरां वाग्भवां मन्त्ररूपां त्रिनेत्रां भजे दण्डिनीं वाक्प्रदां मोक्षदात्रीं शुभां शोभनां शत्रुसंहाररूपां समस्तां सदा मन्दहासां सुरेशीं महापञ्चमी पूजितां पञ्चमीं तां भजे दण्डिनीं कालसङ्केतमूर्तिम् दण्डिनी पञ्चकं स्तोत्रं यः पठेत् भक्तिपूर्वकं सर्वान् कामान् अवाप्नोति गुरुभक्तिं च प्राप्यते।